वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणं शरणं प्रपद्ये। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। यत्पदाम्भोरुहध्यानविध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयं तम्। मानत्वं भगवन्मतस्य महतः पुंसस्तथा निर्णयस्तिस्सः सिद्धया आत्मसंविदखिलाधीशान तत्त्वाश्रयाः गीतार्थस्य च संग्रहस्तुतियुगं श्रीश्रीशयोरित्यमुन्मुद्ग्रन्थानुसन्दधेऽधिपतिः तं यामुनेयं नुमः। श्रीमद्वेङ्कटनाथेन यथा भाष्यं विधीयते भगवद्यामुनेयोक्तगीतासङ्ग्रहरक्षणम्। गीतासु गीता कर्तव्या किमन्यैः शास्त्रसञ्चयैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता। स्वधर्मज्ञानवैराग्यसाध्यभक्त्येकगोचरः नारायणः परं ब्रह्म गीताशास्त्रे समीरितः। स्वधर्मज्ञानकर्मात्मिके निष्ठे योगलक्ष्ये सुसंस्कृते आत्मानुभूतिसिद्ध्यर्थे पूर्वषट्केन चोदिते। मध्यमे भगवत्तत्त्वयाथात्म्यावाप्तिसिद्धये ज्ञानकर्माभिनिर्वर्त्यो भक्तियोगः प्रकीर्तितः। प्रधानपुरुषव्यक्त सर्वेश्वरविवेचनं कर्मधीर्भक्तिरित्यादिः पूर्वशेषोऽन्तिमोदितः इति चतुर्थः श्लोकः गीतार्थसंग्रहोक्तः अस्माभिः अनुसन्धेयः। गीतार्थसंग्रह रक्षानुसारी अस्माभिः अनुसन्धेयः। तत्पूर्वं तृतीयश्लोकस्य रक्षाव्याख्यायाः एकवारं पारायणं कुर्मः। अथ मध्यमषट्कस्य व्यवहितोपायपरत्वमाह। तदर्थ चतुर्थश्लोकस्थ रक्षाव्याख्यानस्य अवलोकनम्। तदादौ तद्भाष्यभागस्य पारायणम्। एवं षट्कद्वयोक्तनानाविधतत्त्वहितविशोधनपरं क्रमादन्तिमषट्कत्रिकद्वयमित्यभिप्रायेण आह। प्रधानपुरुषव्यक्तसर्वेश्वरविवेचनं कर्मधीर्भक्तिरित्यादिः पूर्वशेषोऽन्तिमोदितः। अन्तिमोदितः पूर्वशेषः। पूर्वं षट्कद्वये यः उदितः प्रोक्तः तच्छेषभागः एव तदवशिष्टभागः एव
अन्तिमेन षट्केन उदितः। अन्तिमषट्के पूर्वशेषः उदितः। कः? कर्मधीर्भक्तिरित्यादिः। कर्मयोगः, ज्ञानयोगः, भक्तियोगः इत्यादिः अंतिमे षट्के उदितः। यद्यपि कर्मयोग ज्ञानयोगौ प्रथमषट्केन उक्तौ, द्वितीयेन षट्केन तन्निष्पाद्यः भक्तियोगः उदितः। अत्र तु षट्कद्वये उक्तांशानाम् अवशिष्टः भागः उदितः। नाम कर्मयोग ज्ञानयोग भक्तियोगानां शेषभागः अत्र उदितः इत्यर्थः, अत्र प्रतिपादितः इत्यर्थः। नाम पूर्वोक्त षट्कद्वयस्य अवशिष्टभाग प्रतिपादनेन तयोः द्वयोः अपि षट्कयोः विशोधनम् अत्र भवति। तत्र ये ये संदेहाः समुद्भवन्ति ज्ञानयोगे कर्मयोगे भक्तियोगे च, तेषां समाधानादिकम् अत्र उपलभ्यते। तद्विशुद्धिपरः अयम् अन्तिमः। ग्रन्थेष्वपि शुद्धिपत्रं ग्रन्थोक्तसन्देहादि परिहारपरकं भवति। विशुद्ध्या एव खलु समाधानं लभ्यते। सन्देहाः यत्र जागरिताः भवन्ति इति ज्ञायते, तदानीं तद्विषयक विस्तृतनिष्पादनम् उपपादनं तं सन्देहं निवारयति। अतः विशोधनपरोऽयं तृतीयः षट्कः। अतः तृतीये षट्के ज्ञानयोगोऽपि भवति, कर्मयोगोऽपि भवति, भक्तियोगोऽपि भवति। कर्मविषयकविषय उपपादनमपि भवति, ज्ञानविषयकोपपादनमपि भवति, भक्तिविषयकोपपादनमपि भवति। अतः पूर्वोक्त शेषभागः अन्तिमे उदितः। तत्कथमिति भाष्यानुसारं व्याख्यानानुसारम् आलोकयामः। एवं षट्कद्वयोक्त नानाविधतत्त्वहित विशोधनपरं क्रमादन्तिमषट्कत्रिकद्वयम् इत्यभिप्रायेण आह। प्रधानपुरुषव्यक्तसर्वेश्वर विवेचनं कर्मधीर्भक्तिरित्यादिः पूर्वशेषोऽन्तिमोदितः। प्रधानं कारुणावस्थमचिद्रव्यं पुरुषः अचिन्मिश्रावस्थः विशुद्धावस्थश्च। अव्यक्तं तु
महदादिविशेषान्तं तदारब्धदेवदिर्यं मनुष्यादिरूपं च कार्यजातं सर्वेश्वरविवेचनं सर्वेश्वरः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः इत्युक्तः पुरुषोत्तमः। एतेन अर्वाचीनपरिच्छिन्नेश्वरव्यवच्छेदः समाख्यातेषु सार्था भगवतः समाख्यात एषा सार्था भगवतः अजः सर्वेश्वरसिद्धः इति तन्नामपाठात् अजः सर्वेश्वरसिद्धः सिद्धिः सर्वादिरच्युतः एतेषां विवेचनं परस्परव्यावर्तको धर्मः तेन पृथक्त्वानुसन्धानं कर्मधीर्भक्तिरित्यादिः कर्मयोगादीनां स्वरूपग्रहणम् इत्यादिः इति निर्दिष्टपदार्थवर्गः आदिः यस्य सः इत्यादिः आदिशब्देन तदुपादानप्रकारः तदुपयुक्तशास्त्रवश्यत्वादिकं च गृह्यते। पूर्वशेषः इत्यनेन प्रकृतशोधनरूपतया पुनरुक्तिपरिहारः सङ्गतिप्रदर्शनं च अयं श्लोकः त्रयोदशारम्भभाष्येण स्पष्टं व्याख्यातः। पूर्वस्मिन् षट्के परमप्राप्यस्य वरस्य ब्रह्मणो भगवतो वासुदेवस्य प्राप्त्युपायभूतभक्तिरूप भगवदुपासनाङ्गभूतं प्राप्तुः प्रत्यगात्मनो याथात्म्यदर्शनम् ज्ञानयोगकर्मयोगलक्षणनिष्ठाद्वयसाध्यमुक्तम् मध्यमे च परमप्राप्यभूतभगवत्तत्त्वयाथात्म्यतन्माहात्म्यज्ञानपूर्वक ऐकान्तिकात्यन्तिकभक्तियोगनिष्ठा प्रतिपादिता। अतिशयितैश्वर्यापेक्षाणाहम् आत्मकैवल्यमात्रापेक्षाणाञ्च भक्तियोगस्तदपेक्षितसाधनमिति चोक्तम्। इदानीमुपरितने तु षट्केः प्रकृतिपुरुषतत्संसर्गरूपप्रपञ्चेश्वर तथा प्रपञ्चेश्वर तद्याथात्म्यकर्मज्ञानभक्तिस्वरूपतदुपादानप्रकाराश्च षट्कद्वयोजिता विशोध्यन्ते इति। अत्र त्रिकभेदविवक्षा च षोडशारम्भे दर्शिता। अतीतेन अध्यायत्रयेण प्रकृतिपुरुषयोर्विविक्तयोः संसृष्टयोश्च याथात्म्यं तत्संसर्गवियोगयोश्च गुणसङ्गतद्विपर्ययहेतुकत्वं सर्वप्रकारेण अवस्थितयोः प्रकृतिपुरुषयोर्भगवद्विभूतित्वं विभूतिमतो भगवतो विभूतिभूतात् अचिद्वस्तुनश्चिद्वस्तुनश्च बद्धमुक्त उभयरूपात् अव्ययत्वव्यापरभरणस्वाम्यैः अर्थान्तरतया पुरुषोत्तमत्वेन याथात्म्यं च वर्णितम् इति। तदत्र तृतीयषट्के तत्त्वविशोधनपरं प्रथमत्रिकम् अनुष्ठानशोधनपरं द्वितीयम् इति प्रायिकतया अयं विभागः ग्राह्यः। प्रधानपुरुषव्यक्तसर्वेश्वरविवेचनम् प्रधानम् अचिद्रव्यं
स्पष्टम्। कीदृशमचिद्द्रव्यं कारणावस्थमचिद्द्रव्यं नाम नामरूपविभाग अनर्हमचिद्द्रव्यम् इत्यर्थः। पुरुषः नाम जीवः, जीवः बद्धोऽपि भवति मुक्तोऽपि भवति। अचिन्मिश्रः बद्धः, विशुद्धः मुक्तः नाम अचित् संबंधात् वियुक्तः। बद्ध मुक्त उभयावस्था। मुक्तः इत्युक्त्या एव नित्यः संगृहीतो न भवति। अतः विशुद्धावस्थः इत्युच्यते चेत् तदानीं विशुद्धावस्थः मुक्तोऽपि भवति नित्योऽपि भवति। अनन्तगरुडविश्वक्सेनादयोऽपि भवन्ति, अस्मत्पूर्वाचार्याः अपि भवन्ति। अतः विशुद्धावस्थः बद्धः मुक्तश्च, अचिन्मिश्रावस्थः शुद्धावस्थश्च। प्रधानं पुरुषः अव्यक्तम्, न व्यक्तम् अव्यक्तम्। व्यक्तरूपेण भवति चेत् कार्यरूपं जगत्, अव्यक्तरूपेण भवति चेत् कार्यात् प्राक् विद्यमानं नाम महत्पर्यन्तम्। तदेव व्यक्तम् इति भवति चेत् महदादिविशेषात्। अव्यक्तम् इति भवति चेत् प्रधानात् मूलप्रकृतिः इत्यारभ्य महत्पर्यन्तं। महदपि न भवति तत्पूर्वं। महत्तः आरभ्य विशेषावस्था घटादिरूपावस्था सा व्यक्तावस्था। प्रधानम् एवञ्च पुरुषः, ततश्च व्यक्तः नाम कार्यप्रपञ्चः। पुरुषः अचिन्मिश्रावस्थः विशुद्धावस्थश्च व्यक्तं। व्यक्तं तु महदादिविशेषान्तम्। एवञ्च प्रधानं पुरुषः व्यक्तः एवं सर्वेश्वरः ईश्वरः। अतः तदारब्धदेवतीयं मनुष्यादिरूपं कार्यजातम्। तदारब्धम् इति चेत् पूर्वोक्त आरब्धम् इत्यर्थः। किं तत्? प्रधानं पुरुषः एवञ्च व्यक्तः। प्रधानपुरुषाभ्यां यत् व्यक्तं कार्यजातं प्रपञ्चः, सः प्रपञ्चः कीदृशः यत् देवतीयं मनुष्यस्थावरादिरूपेण विद्यमानः प्रपञ्चः। जीवः प्रधानं प्रकृतिः तदारब्धं तदारब्धं जगत् एवञ्च एतस्य कार्यस्य कृते कारणभूतः ईश्वरः परमपुरुषः। तस्य विवेचनं निरूपणं लक्षणतया प्रतिपादनं। किं नाम प्रधानं कोऽयं पुरुषः
का किमिदं जगत् कश्च अयम् ईश्वरः इति एतेषां निष्कृष्टरूपेण लक्षणतः प्रतिपादनम्। नाम तेषां निरूपणम् इत्यर्थः। तदेव विवेचनम्। तदेव उक्ति सर्वेश्वरः ईश्वरः इति उच्यते चेत् तदानीं राजापि भवति। ईश्वरः इति उच्यते चेत् कश्चन राष्ट्रनायकः अपि भवति। सर्वेश्वरः इत्युक्त्या एतेषां सर्वेषां पूर्वोक्तानां प्रधान पुरुष तद्व्यक्तानाञ्च योऽयम् ईश्वरः इति चेत् परमेश्वरः एव, परमात्मा एव, पुरुषोत्तमः नारायणः एव। अतः सर्वेश्वरस्य तस्य नारायणस्य विवेचनं लक्षणतः प्रतिपादनम् अन्यून अनतिरिक्तत्वेन रूपेण एतेषां स्वरूपनिरूपणम् तृतीये षट्के क्रियते। अतः तद्विवेचनम् इत्युक्तम्। यो लोकत्रयमाविश्य बिभर्ति अव्ययः ईश्वरः इति गीतायाम् उक्तरीत्या यः ईश्वरः प्रोक्तः स एव अत्र सर्वेश्वरशब्देन प्रोक्तः। सम्पूर्णं लोकत्रयं भूलोक भुवर्लोक स्वर्लोकादि सप्तलोकमपि चतुर्दशलोकमपि व्याप्य यः बिभर्ति विशेषेण व्याप्तिं प्राप्य संबंधं प्राप्य यः भरणं करोति सः ईश्वरः अत्र सर्वेश्वरशब्देन प्रोक्तः पुरुषोत्तमः। एतेन अर्वाचीन परिच्छिन्न ईश्वर व्यवच्छेदः। सर्वेश्वरशब्दकथनेन परिच्छिन्न ईश्वराः एवञ्च अर्वाचीन ईश्वराः ये ये भवन्ति ते सर्वेपि व्यावृत्ताः। पुरुषोत्तमः एव अत्र प्रतिपादितः। तस्य विवेचनम् अत्र क्रियते। समाख्या चैष सार्था भगवतः। पूर्वश्लोके यः भगवान् इत्येवं रूपेण प्रोक्तः भगवत्तत्त्वमिति तेन सह अस्य उपपादनम्। एषा समाख्या ईश्वरः सर्वेश्वरः इति समाख्या भगवान् इत्येवं रूपेण यद् उपपादनमभूत् तेन सह समानम् अर्थं भजते। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः इति तन्नाम पाठात्। अजः सर्वेश्वरः सिद्धः सिद्धिः इत्येवं रूपेणैव तन्नाम तस्य नाम पुरुषोत्तमस्य नाम ईश्वरस्य नाम पठ्यते विष्णुसहस्रनामे। तादृशस्य सर्वेश्वरस्य पुरुषोत्तमस्य विवेचनम्। एतेषां परस्परव्यावर्तको धर्मः लक्षणतः उपपादनम्। प्रधानं
पुरुषः तद्व्यक्तः अयं प्रपञ्चः एतेषां विलक्षणरूपेण विद्यमानलक्षणादिप्रतिपादनपुरस्सरं विवेचनं साक्षात् ईश्वरस्य विवेचनं चेत् अव्याप्त्यतिव्याप्त्यसम्भवरूपदोषत्रयरहितत्वेन रूपेण लक्षणतः तदीयस्वरूपविवेचनम् अत्र क्रियते। तृतीये षट्के क्रियते। तेन तेन वा पृथक्त्वानुसन्धानं यदा लक्षणतः परस्पर व्यावर्तकरूपेण धर्माणां विवेचनं भवति तदानीं पुरुषः अन्यः अचित्तत्वमन्यत् कार्यं जगत्येतादृशम् ईश्वरः येभिः सर्वैः अपि नित्यैः मुक्तैः बद्धैः अपेक्षया सर्वथा भिन्नः। अयं बद्धः मुक्तावस्थां प्राप्तुं शक्नोति, मुक्तः अयं कदापि ईश्वरो न भवितुमर्हति। सर्वदा मुक्ताश्च ये परं नित्याः अनन्तगरुडविश्वक्सेनादयः वर्तन्ते मोक्षे लोके तेभ्यः अपि सर्वेभ्यः अपेक्षया अयं पुरुषोत्तमः ईश्वरः जगन्नियामकः उभयविभूतिनायकः सर्वथा अन्यः इति पृथक्त्वानुसन्धानं परमपुरुषस्य भवेत्। एतेषामपि तत्त्वानां परमपुरुषापेक्षया पृथक्त्वानुसन्धानं भवेत्। तादृशरीत्या उपपादनं तृतीये अध्याये अस्मत्कृते उदितः। न केवलं तावदेव पूर्वशेषः अपि अत्र उदितः। कर्मधीर्भक्तिः इति कर्मयोगादीनां स्वरूपग्रहणं कर्मधीर्भक्तिः कर्मयोगः ज्ञानयोगः भक्तियोगः एतेषां स्वरूपग्रहणमिति निर्दिष्टपदार्थवर्गः आदिः यस्य सः इत्यादिः कर्मः कर्मधीः भक्तिः इत्यादिः इति आदिः इति आदिः चेत् कर्म आदिः भक्तिः आदिः एवञ्च ज्ञानमादिः। ज्ञानम् आदिः शब्दः यस्य सः इति चेत् ज्ञानयोगः, कर्म आदिः यस्य सः इति चेत् ज्ञानयोगः कर्मयोगः, भक्तिः आदिः यस्य सः इति चेत् भक्तियोगः। आदिशब्देन तदुपादानप्रकारः तदुपयुक्तशास्त्रवश्यत्वादिकं च गृह्यते। कर्मयोग ज्ञानयोग भक्तियोगादीनाम् उपादानप्रकारः स्वीकृतिप्रकारः कथं कुत्र स्वीकारः कार्यः साधनत्वेन रूपेण एतेषां त्रयाणां योगानाम् अनुसन्धानं कथं कर्तव्यम् एतेषां ग्रहणार्थं योग्यरूपेण शास्त्रवश्यत्वादिकम् अस्मासु कथं भवितव्यं शास्त्रानुगुणरूपेणैव खलु कर्मयोग ज्ञानयोगात् भक्तियोगादीनामपि ग्रहणं कर्तव्यम्। अतः तदुपयुक्तशास्त्रवश्यत्वादिकं च कर्म ज्ञान भक्ति उपयुक्तशास्त्रवश्यत्वादिकं च
यः पूर्वशेषः पूर्वशेषः इत्युक्त्या पूर्वं यदुक्तं तदेव अत्र नोपपाद्यते। पूर्वं यदुक्तं तत्सम्बन्धित्वेन अवशिष्टः उच्यते, नाम तदेव नोच्यते। अतः तृतीयषट्के पुनरुक्तिः नास्ति। पुनरपि कर्मयोगज्ञानयोगकर्मयोगमेव उपपादयति। पूर्वं तदेव उक्तम् षट्कद्वये, उक्तमेव पुनः भणति इति पुनरुक्ति शंका कदाचित् जायेत, अतः पूर्वशेषः इत्युक्तः। अनेन पुनरुक्तिशंका अपहृता। तच्छेषांशः उच्यते, तदवशिष्टभागः उच्यते। तदर्थम् अपेक्षितरूपेण विद्यमानः शेषभागः यः तदनुसन्धानार्थम् अपेक्षितशास्त्रवश्यत्वादिकम् अपेक्षितं तत् उपपाद्यते। अतः पुनरुक्तिपरिहारः एवं संगतिप्रदर्शनं द्वितीयषट्कात् तृतीयषट्कस्य कोऽयं सम्बन्धः संगतिः का इति चेत् एतदेव एषा एव संगतिः। पूर्वशेषोपपादनं पूर्वं ज्ञानयोगकर्मयोगभक्तियोगानां निरूपणमभूत्। इदानीं तेषां त्रयाणामेव शेषः अत्र विविच्यते। न केवलं शेषविवेचनं क्रियते, प्रधानपुरुषव्यक्त सर्वेश्वरविवेचनमपि अत्र क्रियते। प्रधानपुरुषव्यक्त सर्वेश्वरविवेचनपुरस्सरं पूर्वशेषः अन्तिमे षट्के उदितः इत्यभिप्रायः। अतएव यामुनाचार्याणाम् एतद्वचन अनुसन्धानपुरस्सरमेव तदनुगुणरीत्या एव 13 अध्यायस्य आदौ भगवद्भाष्यकारैः रामानुजाचार्यैः भाष्यं विलिखितम्। तत्र अयमंशः यामुनाचार्यैः उपपादितः अयमंशः पूर्वशेषोऽन्तिमोदितः इत्याकारकः अंशः प्रधानपुरुषव्यक्त सर्वेश्वरविवेचनम् इतः 13 अध्यायादारभ्य 18 पर्यन्तेषु क्रियते इत्याकारकः अभिप्रायः भगवद्भाष्यकारैः स्पष्टीकृतः। तदत्र भाष्यवचनमपि उपादाय दर्शयन्ति वेदान्तदेशिकाः। अयं श्लोकः 13 भाष्येण स्पष्टं व्याख्यातः। अयं 4थः श्लोकः स्फुटरूपेण भाष्यकारैरेव आरम्भे व्याख्यातः। तैर्व्याख्यातव्याख्यान अनुगुणमेव दासेन एतत् श्लोकस्य रक्षाव्याख्यानं भाष्यं विलिखितम् इति च स्फुटमुद्घोषयन्ति। स्पष्टमयं श्लोकः व्याख्यातः किमिति पूर्वस्मिन् षट्के परमप्राप्यस्य परस्य ब्रह्मणो भगवतो वासुदेवस्य प्राप्त्युपायभूतभक्तिरूप भगवदुपासनाङ्गभूतं प्राप्तुः प्रत्यगात्मनः याथात्म्यदर्शनं निष्ठाद्वयसाध्यमुक्तम्। ज्ञानयोगकर्मयोगनिष्ठा ज्ञानकर्मात्मिके निष्ठे योगलक्ष्ये
ज्ञानकर्मात्मिके निष्ठे ज्ञानयोग कर्मयोग लक्षण निष्ठाद्वयम् उक्तम्। ज्ञानयोग कर्मयोग रूप निष्ठाद्वयेन किं साध्यते इति चेत् परमपुरुष याथात्म्यदर्शनं भवति। केवलं परमपुरुष याथात्म्यदर्शनं न भवति, स्वात्मयाथात्म्यदर्शन पुरस्सरं परमपुरुष याथात्म्यदर्शनं भवति। स्वामपि स्पष्टम् अवगत्य परमपुरुषमपि अयम् ईदृशः ईदृशस्वभावः इति परिच्छिद्य अवगन्तुं शक्नोति। यद्यपि पूर्वं सः परमपुरुषः परिच्छेत्तुम् अयोग्यः आसीत्, शक्यः नासीत्, इदानीं शक्तो भवति। तत् स्पष्टयति। पूर्वस्मिन् षट्के परमप्राप्यस्य परम भगवतो वासुदेवस्य षट्कद्वयं तत्र पूर्वस्मिन् प्रथमे षट्के यद् प्राप्त्युपायभूत भक्तिरूप भगवदुपासनं परमपुरुषप्राप्तौ उपायभूता या भक्तिः सा भक्तिः एव भगवदुपासनं। तदंगभूत प्रत्यगात्मदर्शनं। कोऽयं प्रत्यगात्मा प्राप्ता, प्राप्तुः प्रत्यगात्मनः याथात्म्यदर्शनं। भक्तिरूप उपायः साधनरूपेण वर्तते, तस्य अंगरूपेण भगवद्याथात्म्यज्ञानमपि अपेक्षितं, स्वात्मयाथात्म्यज्ञानमपि अपेक्षितम्। तदुभयमपि ज्ञानयोग्य कर्मयोग निष्ठा साध्यम्। ज्ञानयोग कर्मयोग निष्ठा भवति चेत् योगः अवाप्तो भवति। योगः इति चेत् भक्तिरेव, सम्बन्धः एव। अतः ज्ञानयोग कर्मयोगौ योगलक्ष्यभूतौ इति दर्शयन्ति। भगवद्योगमेव लक्ष्यम् अनयोः द्वयोः। भगवत्प्राप्तिरेव लक्ष्यम् इत्यर्थः। तयोः उपपादनं पूर्वस्मिन् षट्के विहितम् इति दर्शयन्ति। मध्यमे च प्रथमे षट्के द्वितीये षट्के भक्तियोग निष्ठा प्रतिपादिता। वाक्यस्य अन्तिमं भागं पश्यन्तु। सा भक्तिः का? सा भक्तिः एव योगरूपा। भक्ति एव योगः। भक्तियोगः कः? ऐकान्तिकभक्तियोगः, आत्यन्तिकभक्तियोगः। सः भक्तियोगः यद् ज्ञानपूर्वकं किं ज्ञानं? भगवज्ञानं, भगवद्विषयक याथात्म्यज्ञानं। भगवत्तत्व याथात्म्यज्ञानं, भगवत्तत्वमाहात्म्यम् उभयमपि अवगतं भवेत्। तदवगति पुरस्सरमेव परमपुरुषे एषः निष्ठः भवति, निःशेषेण स्थितः भवति। अतः
परमप्राप्य भूतः योऽयं परमपुरुषः भगवान् तदेव तत्त्वं स एव हिततमः इति स्पष्टरूपेण यथार्थरूपेण अवगत्य यथार्थरूपेण अवगमनं चेत् तन्माहात्म्यज्ञानादिकं भवति चेदेव यथार्थरूपेण ज्ञानं भवति। अतः एतद्विना अन्यः मार्गः नास्ति, सः एक एव अन्तः। एषः एक एव अन्तिमः उपायः, तत्परम् अन्यः उपायो नास्ति। प्रेमपूर्वक ज्ञानमस्ति खलु, ज्ञानधारा ज्ञानसन्ततिः ध्यानं प्रेमपूर्वकमनुध्यानं, तद्विना अन्यो मार्गो नास्ति, स एव अन्तिमः उपायः। एकान्तिक आत्यन्तिक भक्तियोगे निष्ठः, तादृश निष्ठा तत्र प्रतिपादिता। कुत्र? द्वितीये षट्के मध्यमे भक्तियोगः प्रकीर्तितः, मध्यमे भक्तियोगः प्रकीर्तितः। अतः भगवद्यामुनाचार्योक्त गीतार्थसंग्रह अनुगुणरूपेणैव भाष्यकारैः भाष्यं व्यधायि तत्र तृतीयषट्कस्य आरम्भे 14 अध्याय भाष्ये आदौ एव अयं श्लोकः व्याख्यातः। तृतीयः प्रथमद्वितीययोः श्लोकयोः व्याख्यानपुरस्सरमेव व्याख्यातः। अतिशायित ऐश्वर्यापेक्षाणाम् आत्मकैवल्यमात्रापेक्षाणाञ्च भक्तियोगः तत्तदपेक्षितसाधनमिति च उक्तम्। भक्तियोगः साधनम्। ये परम् आत्मकल्याणमात्रमपेक्षन्ते, अतिशायितमैश्वर्यमपि अपेक्षन्ते, तेषां कृतेपि इदमेव साधनं। ज्ञानयोग कर्मयोग भक्तियोगं विना ते ऐहिकमपि सुखं न अवाप्तुमर्हन्ति। ऐहिकसुखापेक्षिणामपि इदमेव साधनं। तदपि च अत्रैव प्रोक्तं, नाम षट्कद्वये एव उपपादितं। सत्यं खलु? कर्माद्यनुष्ठानेन प्रारब्धं यद्यदैश्वर्यादिकम् अनेन आत्मना अवाप्तव्यं तत्सर्वं स्वतः एव प्राप्तं भवति, यतो हि एषः मोक्षाधिकारी अभवत्। साक्षात् मोक्षं तु एषः प्राप्तुं न शक्नोत्येव, प्रारब्धं तु अनुभूयैव भवेत्। आम्, तत्र किञ्चिदिव सङ्कोचविकासादिकं भगवत्कृपया भवितुमर्हति, परन्तु अनुभोक्तव्यम्, अवश्यम् अनुभोक्तव्यं कृतं कर्म शुभाशुभम्। अतः स्पष्टयति अतिशायित ऐश्वर्यापेक्षाणाम् आत्मकैवल्यापेक्षाणाञ्च। केवलम् आत्मकैवल्यमेव
ಕೇವಲ ರೂಪೇಣ ಆತ್ಮನಃ ಕಲ್ಯಾಣಂ ಯೇ ಪ್ರಾಪ್ತುಮ್ ಅಭಿಲಷಂತಿ ತೇಷಾಂ ಕೃತೇಪಿ ಇತಃ ಏವ ಏತತ್ ತ್ರಿತಯಾದೇವ ಜ್ಞಾನಯೋಗ ಕರ್ಮಯೋಗ ಭಕ್ತಿಯೋಗೈರೇವ ಅವಾಪ್ತಿಃ ಅತಃ ತೇಷಾಂ ಕೃತೇಪಿ ಇದಮೇವ ಸಾಧನಂ इति च उक्तम् इति षट्कद्वयस्य अर्थानुसन्धानं विधाय इदानीम् उपरितने षट्के तृतीये षट्के षट्कद्वयोदिता विशोध्यन्ते वाक्यस्यान्ते षट्कद्वये उक्ताः विशोध्यन्ते विशेषेण शोध्यन्ते षट्कद्वयोक्तं किं ज्ञान कर्म भक्तिः तद्योगः एव तस्य विशिष्टं शोधनं क्रियते नाम तदुक्तमेव अत्र नोपपादयन्ति तदतिरिच्य तच्छेषः अर्थः तदर्थमपेक्षितः अर्थः एतत् शोधनेन पूर्वं शुद्धिं प्राप्नोति स्फुटं प्राप्नोति बहुलं भवति अनायासेन उक्तमर्थम् अधिगन्तुं समर्थो भवति तथा उपपादनं तृतीये षट्के भवति कथम प्रकृति पुरुष तत्संसर्ग रूप प्रपंच प्रधान पुरुष व्यक्त सर्वेश्वर विवेचनमस्ति खलु श्लोकः अतः प्रकृतिः पुरुषः तत्संसर्ग रूप प्रपंचः तद्व्यक्त प्रपंचः एवञ्च ईश्वर तत्त्वम् ईश्वरः तद्विवेचनं तस्य विशिष्टरूपेण ज्ञानं याथात्म्य ज्ञानम् इत्यर्थः ईश्वर तद्याथात्म्य ज्ञानम् एवं कर्मधीर्भक्तिरित्यादिः कर्म ज्ञान भक्ति स्वरूपं तदुपादान प्रकारश्च तस्य स्वीकृति प्रकारः तदुपादान प्रकारः आदिशब्देन तदुपादान प्रकारः तदुपयुक्त शास्त्रवश्यत्वादिकं च गृह्यते इति यत् रक्षायां वेदान्तदेशिकैः उक्तं तेऽपि स्वतः स्वकपोलकल्पितं किमपि नोपपादयन्ति पूर्वाचार्यैः विशेषतः भाष्यकारैः भगवद्रामानुजाचार्यैः भणितमेव विस्तारयन्ति तत्पादानप्रकाराश्च षट्कद्वयोदिताः विशोध्यन्ते षट्कद्वये उक्ताः एव अर्थाः विशेषेण शोध्यन्ते अतः पुनरुक्तिः नास्ति इत्यपि अवगतं भवति अतः आदौ प्रोक्तं खलु अयं श्लोकः त्रयोदशारम्भभाष्ये भाष्यकारैः स्पष्टं व्याख्यातः इति प्रतिज्ञाय तद्वाक्यमेव उपादाय अत्र अस्मत्कृते स्फुटं श्लोकसारं दर्शयन्ति अत्र त्रिकपे भेद विवक्षा च षोडशारम्भेन ऋषिता त्रिकभेदम् अत्र क्रमात् अन्तिमषट्कत्रिकद्वयम् इत्यभिप्रायेण आह इत्युक्तं खलु
अन्तिमषट्कत्रिकम् अन्तिमषट्के त्रिकद्वयं प्रथमत्रिके प्रधानपुरुषव्यक्तसर्वेश्वरविवेचनम् अन्तिमत्रिके कर्मधीर्भक्तिरित्यादिः पूर्वशेषः इति त्रिकद्वयेन उक्तमित्युक्तं खलु तत्कथं पूर्वाचार्यैः उपपादितरीत्या उपपाद्यते इति चेत् तदपि षोडशाध्यायभाष्ये तैः प्रतिपादितं 16, 17, 18 इति अध्यायत्रिकं भवति खलु अतः तदारम्भभाष्ये तैः स्फुटं विवेचितम् भाष्यकारैः रामानुजाचार्यैः त्रिकभेदविवक्षा च षोडशारम्भेदविषिता किमिति अतीतेन अध्यायत्रयेण नाम 13, 14, 15 इति त्रयेण प्रकृतिपुरुषयोः विविक्तयोः संसृष्टयोश्च याथात्म्यं यद् प्रधानपुरुषव्यक्तसर्वेश्वरविवेचनं तत्संसर्गवियोगयोश्च गुणसङ्गतद्विपर्ययकहेतुकत्वं सर्वप्रकारेण अवस्थितयोः प्रकृतिपुरुषयोः भगवद्विभूतित्वं विभूतिमतो भगवतो विभूतिभूतात् अचिद्वस्तुनश्चिद्वस्तुनश्च बद्धमुक्त उभयरूपात् अव्ययत्वव्यापनभरण स्वाम्यैः अर्थान्तरतया पुरुषोत्तमत्वेन याथात्म्यञ्च वर्णितम् इति तदत्तृतीयषट्के तत्त्वविशोधनपरं प्रथमत्रिकम् अनुष्ठानशोधनपरं द्वितीयमिति प्रायिकतया अयं विभागः अतीतेन अध्यायत्रयेण 13, 14, 15 किमुक्तं प्रकृतिपुरुषयोः विविक्तयोः संसृष्टयोश्च याथात्म्यं प्रकृतिपुरुषयोः याथात्म्यदर्शनं विसृष्टयोः अपि प्रकृतेः अपि पृथग्रूपेण यथार्थत्वम् एवं चित्तत्वस्यापि चेतनस्यापि स्वरूपं यथार्थं स्वरूपं कार्यकाले प्रकृत्या संसृष्टः भवति मोक्षकाले प्रकृत्या वियुक्तः भवति अतः तत्सम्पर्कः तद्वियोगः तत्संसर्गवियोगयोश्च गुणसङ्गतद्विपर्ययहेतुकत्वं तत्संसृष्टयोः वियोगयोश्च गुणसङ्गतिः भवति तत्र केवलं सत्त्वगुणः अस्ति चेदपि प्रकृतिसंसृष्टः अस्त्येव रजस्तमसोः अपाकरणेनापि येषः सत्त्वेन पूर्णः तदानीमपि प्रकृत्या संसृष्टः एव सर्वथा प्रकृत्या विसृष्टः इति चेत् तदानीं शुद्धसत्त्वः भवति अयम् अतः गुणसङ्गतिः गुणेन सह सम्बन्धः तद्विपर्ययः तद्राहित्यं गुणराहित्यं कदा भवति एतस्य कृते सत्त्वगुणरमो तमोरूपगुणराहित्यं येभिः गुणैः त्रिभिः सत्त्वरजस्तमोरूपैः अतीतः अपि भवति अतीतः एव सत्त्वपूर्णः अयं गुणातीतः इत्युच्यते गुणातीतः स उच्यते गीतावाक्यं तत्सर्वं तत्र उपपाद्यते
सर्वप्रकारेण अवस्थितयोः प्रकृतिपुरुषयोः भगवद्विभूतित्वं नाम सत्त्वगुणरजोरूपगुणत्रय विशिष्टः भवति चेदपि अयं चेतनः भगवद्विभूतिभूतः तद्रहितः शुद्धसत्त्वरूपेण भवति तदानीमपि भगवद्विभूतिरूपः नित्यरूपेण शुद्धसत्त्वः एवं रूपेण नित्यः तदानीमपि भगवद्विभूतिभूतः एव सुप्तरूपेण वर्तते कारणावस्थायां वर्तते तदानीमपि भगवद्विभूतिभूतः एव नाम भगवदैश्वर्यरूपेणैव विद्यमानः तदधीनः एव इत्यर्थः मम समीपे शतरूप्यकमस्ति चेत् सा विभूतिः मदधीना खलु एवं परमपुरुष अधीने एषः चेतनः कारणावस्थायां कार्यावस्थायां च वर्तते इति चेत् एषः चेतनः तद्विभूतिभूतः एव अचेतनमपि निखिलं कारणावस्थं कार्यावस्थं भगवद् विभूतिरूपमेव विभूतियोगः आगतः सर्वमहमेव इति दर्शयति विभूतिमतः भगवतः विभूतिभूतात् अचिद्वस्तुनः चिद्वस्तुनश्च भिन्नभेदः विभूतिमान् भगवान् ऐश्वर्यवान् भगवान् परन्तु ऐश्वर्यमेव सः न चेतन एव न सः न शुद्धचेतनः अपि सः न अहं ब्रह्मास्मि इत्येवं रूपेण वाक्येन भ्रमात् अर्थानुसन्धानं कृत्वा चेतन एव परमपुरुषो भवति इत्येवं रूपेण अनुसन्धानादिकं सर्वथा विरुद्धम् इति दर्शयितुम् उपपादयन्ति विभूतिभूतात् चिद्वस्तुनः अचिद्वस्तुनश्च बद्ध मुक्त उभयरूपात् सः भिन्नः कुतः तस्मिन् व्ययो न भवति अव्ययः सः व्याप्य विद्यमानः अव्ययत्व व्यापनत्वं भरणत्वं सः एव भरणं करोति सर्वस्यापि स एव स्वामिरूपेण भवति स्वाम्यत्वम् इत्यादिभिः सर्वथा अयं पुरुषोत्तमः ईश्वरः अर्थान्तरः भिन्नः चेतनात् भिन्नः बद्धचेतनात् मुक्तचेतनात् नित्यचेतनात् भिन्नः अचेतनात् कारुणावस्थात् कार्यावस्थात् अपि सर्वथा भिन्नः यद्यपि तद्विभूतिः परन्तु सः परमपुरुषः येभिः सर्वैः अपि सर्वथा अर्थान्तरभूतः कुतः तस्य भरणं करोति तस्य शरीरीरूपेण अवतिष्ठते तस्य स्वामिरूपेण भवति तस्य नियमनं करोति तस्य ऐश्वर्यरूपेण विभूतिरूपेण एतत् सर्वं भवति अतः सः परमपुरुषः सर्वथा अर्थान्तरभूतः पुरुषोत्तमः इति तदीयं याथात्म्यं चेतन द्रव्याणाम् ईश्वर तत्त्वस्य च यथार्थत्वम् अत्र प्रतिपादितम् तृतीये षट्के प्रथमत्रिकेण अतः वदन्ति तृतीये षट्के तत्त्वविशोधनपरं प्रथमत्रिकम् अनुष्ठानशोधनपरं द्वितीयम् तस्य प्रकारः पृथक्त्वा अनुसन्धानमस्ति खलु अनुसन्धानं कर्तव्यं तदेव अनुष्ठानं तत्प्रकारः तदुपादानप्रकारः
तदुपयुक्तशास्त्रवश्यत्वम् इत्यादिकञ्च तत्र द्वितीये त्रिके कुत्र अन्तिमषट्कस्य द्वितीयत्रिके उपपाद्यते। इति प्रायिकतया अयं विभागः। कदाचित् अन्यः अंशः अन्यत्रापि उपपादितः भवेत्, अधिकरूपेण प्रधानरूपेण मुख्यरूपेण अयं विभागः अस्माभिः ग्राह्यः। कदाचित् एकस्मिन् श्लोके प्रथमत्रिके एव कदाचित् कुत्रचित् अनुष्ठानविशोधनपरं वाक्यम् आगतम् इति कृत्वा तत्तत्र उपपादः अन्यून अनतिरिक्तत्वेन रूपेण विद्यमानः अयं विभागः नास्ति, प्रायिकरूपेण विद्यमानः अयं विभागः। अधिकांशरूपेण एवमेव निरूपणं वर्तते। अतः अयं विभागः विविच्य समुपदर्शितः परमाचार्यैः श्रीमद्यामुनाचार्यैः। अतः तदनुगुणरीत्या एव भाष्यकारैः इदं स्फुटरूपेण व्याख्यातम्। अतः अयं श्लोकः तृतीयषट्क सार सर्वस्वसंग्रहरूपः अस्माभिः अनुसन्धेयः। प्रधानपुरुषव्यक्तसर्वेश्वरविवेचनं कर्मधीर्भक्तिरित्यादिः पूर्वशेषोऽन्तिमोदितः। श्रीमते रामानुजाय नमः।